Not needed. Better. Yes. Hare Krishna, everybody. Chalo, start. Welcome to Mohini Ekadashi. It's a very auspicious day. Ekadashi day is you get more fruit than any other day, and particularly doing devotion service. Ekadashi day is wonderful. So this day we chant more rounds. We reduce our eating. We do not eat grains. We do not waste time in so many ways by sleeping other thing. Try to chant more this day. And this is a wonderful thing. I think we're doing for around 2 years now, chanting Gita Shlokas on Ekadashi. So today Shiv Prasad Prabhu will start it. Okay. Hare Krishna. Om Ajnanatimirandasya Jnananishlalakaya Chakshurumi Unmilitamena Tasmai Shri Gurave Namah. Shri Chaitanya Manovistam Sthapitam Yena Bhutale Swayam Rupa Gadamyam Dadan Sapadantikam Vandeham Shri Guru Shri Yuttapada Kamalam Shri Guru Vaishnavancha Shri Rupam Sagrajatam Sagana Raghunatantam Sajivam Sadvaitam Savadutam Parijanajatam Krishna Chaitanya Devam Shri Radha Krishna Padam Sagana Vata Shri Vishakanitam Namo Om Vishnupadaya Krishna Preshaya Bhutale Srimate Bhaktivedanta Swami Nami Namaste Saraswati Devi Gauravani Pracharni Nirvishesh Shunyavadi Pashyata Deshatai Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Hare Krishna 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 Hare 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 Rama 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 Hare. We can chant Gita Mahatmya same shloka. Gita Shasham Idam Punyam Yapate Prayata Guman Vishnu Padam Avapanoti Vayashoka Divarjita. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in his life, and one's next life will be spiritual. Gita Adhyayana Shilasya Pranayama Parasya Cha Naiva Shanti Papani Purvajanma Kritani Cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam bhumsam jalasnanam dine dine sakrat gitam vashishnanam samsaramallanashanam. One may cleanse himself really by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Anya Shastra Vistare Ya Swayam Padmanabhasya Mukha Padmat Vinishtita. Because Bhagavad Gita is spoken by the Supreme Person of Godhead, one need not read any other Vedic literature. One need not only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will sufficient because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Person of Godhead. Bharatamrita sarvasvam Vishnurvakta vinishchitam Gita gangodam pitva punarjanmana vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself, the original Vishnu. Sarva Upanishad Gavo Dokta Gopalanandana Partho Vassa Sudhir Bhokta Duktam Gitamritam Mahat. This Gita Upanishad, Bhagavad Gita, the essence of all Upanishad, is just like a cow, and Lord Krishna, who is famous as a cow boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectar and milk of Bhagavad Gita. Ekam Shastram Devaki Putram Gitam Eko Deva Devaki Putra Eva Eko Mantra Tasya Namani Yani Karmani Karmapi Ekam Tasya Devasya Seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare. Let there be one work only, the service of the Supreme Person of the Godhead.
So, Devika Mataji, who is sharing the book? Hare Krishna Prabhu. Netravati Mataji, she's already co-host Prabhu. No, she is okay. Her computer is not working. She is telling. Yeah, book is ready, Prabhuji. She will share Prabhu. Yeah. Share the book. The first chapter is Chitra Mataji Prabhu. Hare Krishna Chitra Mataji. Devika, I'll make you the host. Okay? Okay. So you will be able to assign on that one. Okay, na? Sure. Otherwise, somebody has to do that. Okay, chalo, done. Thank you. Hare Krishna. Hare Hare Krishna Krishna. Chitra Mataji. Hare Krishna. I'll start. Devika Mataji, Oh. you can project that person, the screen video. Prabhu. Mataji, you can start the video, Mataji. Yeah, we request all devotees to keep your video on when you are chanting your chapter. Mataji, can you hear us? You are muted, Mataji. Oh, it's okay. Yes, now it's fine. You can start, Mataji. Okay. Hare Krishna. Om Shri Paramatmane Namaha. Ata Pratamodhyayah. Dhritarashtra Uvacha. Dharmakshetre Kurukshetre. Samavetaayuyutsavah. Mamaka Pandavaschaiva. Kim Akurvata Sanjaya. Sanjay Uvacha. Drishtva tu Pandavanekam Vyudam Duryodhanastada Acharyam Upasangamya Raja Vachanam Abravit Pashyaitam Panduputranam Acharya Mahatim Chamum Vyudam Drupadaputrena Tava Shishyena Dhimata Atra Shura Maheshvasa Bhimarjuna Samayudhi Yuyuddhano Viratascha Drupadascha Maharatah Drishtaketuschekitanah Kashi Rajascha Viryavan Purujit Kunti Bojascha Saibascha Narapungavah Yudamanuscha Vikrantah Uttamaujaschа Viryavan Saubhadro Draupadeyascha Sarva eva Maharatah Asmakam tu Vishishtaye Tani Bodhadvijotama Nayaka Mama Sainyasya Samyartam Tan Bravimite Bhavan Bhishmascha Karnascha Kripascha Samitinjayah Ashwattama Vikarnascha Saumadattistataiva cha Anye cha Bahava Shura Madarte Tyakta Jivitah Nana Shastra Praharanah Sarve Yuddha Visharadah Aparyaptam tadasmakam balam bhishmabhirakshitam paryaptam twidam etesham balam bhimabhirakshitam anyeshu cha sarveshu yatha bhagam avastitah Bhishmam eva bhirakshantu bhavantas sarva eva hi Tasya sanjanayan harsham Kuru vridha pitamah Simhanadam vinadyuchaihi Shankam dadmau pratapavan Tata shankascha beryascha Panavanaka gomukah Sahasaivaabhyahanyanta Sashabdastu mulo bhavat ततश्वेतेर्हयेर्युक्ते महती स्यन्दने स्थितौ
माधवा पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मवृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सुभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यानुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदम् आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं या एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवं युक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखातः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यात्स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टः विषीदन् इदमब्रवीत् अर्जुन उवाच दृष्ट्वेमां स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपस्तुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिधय्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्दः किं भोगे जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्र
पौत्राः तथैव च पितामहाः मातुलाश्वासुरा पौत्राः स्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य दार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन पापम् एवाश्रयेदस्मान् हत्वैतान् आततायिनः तस्मान्नारहा वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखेन श्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न्यनेयम् अस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मनष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नारकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषेरेते कुलघ्नानां वर्णशङ्करकारकैः उच्चादन्ते दातिधर्माः कुलधर्मास्तशाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नारके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः दार्तराष्ट्रारणे हन्युः तन्मे क्षेमन्तरं भवेत् संजय उवाच एवं युक्तार्जुनः सांख्ये रतोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे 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 राम हरे राम हरे कृष्ण हरे राम हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। Shobha Mali Mataji, you can unmute yourself and switch on your video, please. Shobha Mali. Shobha Mataji, you there? Mataji was there. I think just now, I think she dropped.
Krishnan Prabhu, you want to start chapter 2? When she comes, I will inform you. Krishnan Prabhu. Okay, I'll unmute you. Okay, she's back. Shubha Mataji, you can start. Hare Krishna. Hare Krishna. Om Atha Paramatmani Namaha. Atha Dvitiyodhyayaha Sankhya Yogaha. Sanjaya Uvacha Tam Tatha Kripaya Vishtam Ashrupurna Kulekshanam Vishidantam Idam Vakyam Uvacha Madhusudanaha Shri Bhagavanuvacha Kutastva Kashmalamidam Vishami Samupastitam Anaryajustam Aswaryam Akirtim Karamarjuna Klaimbam Masmagama Partha Naitatva Yupapadyati Shudram Hridaya Daurvalyam Tekto Tishtha Parantapa Arjuna Uvacha Katam Bhishmam Aham Sankhe Dronam Cha Madhusudana Ishubhi Pratiyotsyami Pujarha Varisudana Guru Nahitva Mahanubhavan Shriyo Bhunkyo Bhakshimi Prihaloki Hatvarta Kamam Stu Guru Nihaiva Bunjiya Bhogan Rudirat Pradigdhan Nachaidvidan Kadaranno Gariyaha Yadva Jayema Yadiyavano Yujayu Yani Vahatvana Jiji Visheshamaha Devastita Pramukhe Dartra Rashtra Karpanya dosho pahata svabhavaha Prichami tvam dharma sammudha cetaha Yashreyasyanishchitam bruhi tanme Shishyasteham shadimam tvam prapannam Nahi prapashyami mapanujadam yachokamuchoshanamindriyanam Avyapya bhuma vasapatnam vruddham Rajam suranam apichadipatyam Sanjaya uvacha Eva muktam rishikesham Gudakesha parantapaha Nayotsya iti govindam Uktva tushnim babhuvaha Tamuvacha rishikeshaha Prahasanniva bharata Senayorubayor madhye Vishidantam idam vachaha Shri Bhagavanuvacha Ashocyananvashocastvam Pragnavadamscha bhashase Gatasun agatasumscha Nanushocanti panditaha Natvevaham jatunasam Natvam nime janadipaha Nachaiva na bhavishyamaha sarve vayamata param dehin osmin yata dehe kaumaram yavvanam jara tata dehantara praptihi dhirastatra na muhyati matra spashtantu kaunteya sitoshna sukha dukkadaha Agamapayino nityaha tam titikshasva bharata yam hina vyatayante te purusham purushashrabha samadukka sukam dhiram sombrutatvaya kalpati nasato vidyate bhavaha na bhavo vidyate sataha Ubhayorapi drushtom tvaha svanasyostatvadarshibhihi
अविनाशि तु तद्विद्धि येन सर्वम् इदं ततम् अविनाशम् अव्ययास्यास्य न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहाः नित्यसोक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतोः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा अविनाशिनं नित्यं येनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अतच्चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्माद् अपरिहार्यार्थे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि चावेक्ष न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारं अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम् ईदृशम् अतच्चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पाप अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य चाकीर्तिं मरणादितिरिच्यते भयाद्रणा उपरतं मस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून्
वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि येषा ते हि विता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रम अनाशोस्ति प्रत्यवायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् याम् इमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरताः पार्थ नान्यत् अस्तीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेमात्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मा फलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि योगस्था कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगान् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितिरश्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रपतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधी किं प्रभाषेत किम् आसीत व्रजेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते
तदोच्यते दुःखेष्वनुद्विग्मनाः सुखेषु विगतस्प्रभुः पीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते य सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरति चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्यः परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्यः युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरहस्योपजायते प्रसन्नचेतसो ह्याशुः बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो विधीयते तदस्य हरति प्रज्ञां वायुर्नावं विभाम्भसि तस्माद्यस्य महाबाहुः निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापं प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् उमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति येषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः।
कृष्ण हरे कृष्ण राम कृष्ण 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 हरे कृष्ण हरे कृष्ण हरे हरे राम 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 हरे हरे राम हरे राम Chai Devi Mataji, unmute yourself. Mataji, unmute yourself. Chai Devi Mataji. Mataji, we can't hear you. You have to unmute. Chai Devi Mataji, unmute Madi. Mataji, unmute Madi. ಯಾರೋ ಹಾಕೊಂಡ್ರು Chai Devi Mataji, unmute Madi. ಇಲ್ಲ ಯಾರೋ ಹಾಕೊಂಡಿದ್ದಾರೆ ಬೇರೆಯವರು ಇಲ್ಲ ಪರವಾಗಿಲ್ಲ, ಈಗ ನೀವು ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ಮಾತಾಜಿ, ನಿಮ್ಗೆ ಕಾಣ್ತಾ ಇದೆ. श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोग। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धे जनार्दन तत् किं कर्मणि घोरे मा नियोजयसि केशव। व्यामिश्रेण इव वाक्येन बुद्धिं मोहायसि इव मे तत् एकं वद निश्चित्य येन श्रेया अहम् अप्नुयाम्। श्रीभगवान् उवाच लोकोऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणाम् अनारम्भात् नैष्कर्म्यां पुरुष अश्नुते न च सन्न्यासनात् एव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणम् अपि जातु तिष्ठति अकर्मकृत् कार्यते हि अवशं कर्म सर्वं प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरन् इन्द्रियार्थेन विमूढात्मा मिथ्याचारा सह उच्यते। यस्त्विन्द्रियाणि मनसा नियमम् आरभते अर्जुन कर्मेन्द्रियै कर्मयोगम् आसक्त सा विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेत् आक्रमणः। यज्ञार्थकर्मण अन्यत्र लोका अयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गा समाचरा। सा यज्ञा प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्यं एष वस्तु इष्टकामधुक् देवान् भावयता अनेन ते देवा भावयन्तु वा परस्परं भावयन्तः श्रेयं परम् अवाप्स्यतः। इष्टान् भोगानि वो देवा दासन्ति यज्ञा भाविताः त्रैधत्तान् अप्रादयोभ्यः यो भुक्ते स्तेन एव सः। यज्ञशिष्टाशिनं सन्तः मुच्यन्ते सर्वकिल्बिषै भुजन्ते ते तु अगमपापाः ये पच्यन्ति आत्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भव यज्ञात् भवति पर्जन्य यज्ञकर्मसमुद्भवः।
कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरा समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं न अनुवर्तयति इह या अज्ञायु इन्द्रिया रामा मोगं पार्थ स जीवति यस्मात् आत्मरतिरेव स्यात् आत्मतृप्तश्च मानव आत्मनैव सा सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्या कृतो नार्थः न कृतो नेह कश्चन न चास्य सर्वभूतेषु कश्चिद्धर्तव्यपाश्रयः तस्मात् असक्तं सततं कार्यं कर्म समाचर आसक्त हि आचरेण कर्म परम् आप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि यत् यथा आचरति श्रेष्ठ तत् एव तरा जनः सा यत् प्रमाणं कुरुते लोकत् तत् अनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किंचन नानावाप्तम् अवाप्त्यं वर्त एव च कर्मणि यदि अहं न वर्तेयं जातु कर्मण्य अतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उस्सीदियुम् इमे लोका न कुर्यायं कर्म चेत् अहं शङ्करस्य च कर्ता स्याम् उपाहन्याम् इमा प्रजा सक्तकर्मणि अविद्वांस यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा आसक्तः चक्रेषु लोकसङ्ग्रहम् न बुद्धिभेदं जनायेत् अज्ञानं कर्म संगिनां जोषये सर्वकर्माणि विद्वान् युक्ता समाचरम् प्रकृतै क्रियमाणानि गुणै कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित् महाभावो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतै गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृष्णविधं अन्धान् कृष्णवित् न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य आध्यात्मचेतसा निराशीं निर्ममो भूत्वा युधस्वाविगतज्वरः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्त अनुसूयन्त मुच्यते ते अपि कर्मभिः ये तु एतत् अभ्यसूयन्त न अनुतिष्ठन्ति मे मतम् सर्वज्ञाना विमूढान् तान् विद्धि नष्टान् अचेतसः सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्य इन्द्रियस्यर्थे रागद्वेषौ व्यवस्थितौ तयो न वशम् आगच्छेत् त्वो हि अस्य परिपन्थिनो श्रेयान् स्वधर्म विगुणाः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेया परधर्मा भयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वार्ष्णेय
बलादि इव नियोजितः। श्रीभगवान् उवाच काम एषा क्रोध एषः रजो गुणसमुद्भवः महाशनो महापाप्मं विद्धि एनम् इह वैरिणम्। धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च यथा उल्बेन आवृतो गर्भः तथा तेन इदम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण अनलेन च। इन्द्रियाणि मनोबुद्धिः अस्य अधिष्ठानम् उच्यते। एतैः विमोहयति एषः ज्ञानम् आवृत्य देहिनम्। तस्मात् त्वम् इन्द्रियाणि अधौ नियमं भरतर्षभ पाप्मानं प्रजहि एनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि परण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः। एवं बुद्धे परं बुद्ध्वा संस्तभ्य आत्मना जहि शत्रुं महाभावो कामरूपं दुरासुधम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण। हरे कृष्ण हरे कृष्ण हरे राम हरे राम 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 हरे Hare Ram, Hare Ram, राम राम Ram राम Ram, हरे हरे Hare हरे Hare, कृष्ण हरे हरे कृष्ण हरे कृष्ण राम हरे राम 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 Ram हरे Ram, Hare हरे Hare, हरे Hare कृष्ण Krishna, Hare Hare, Hare राम Rama. Asha Sharma Prabhu, mute yourself. Asha Sharma Prabhu. ओम श्री परमात्मने नमः। अथ चतुर्थो अध्याय। श्री भगवान् उवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययम् विवस्वान् मन्वे मनुरिक्ष्वाकवे अब्रवीत् एवं परम्परा प्राप्तम् इमं राजऋषयो विदु सकाले नेह महता योगो नष्ट परन्तपा स एवायं मया तेद्य योग प्रोक्त पुरातन भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम्। अर्जुनवाच अपरं भवतो जन्म परम जन्म विवस्वत कथमेद विजानीयाम् त्वमादौ प्रोक्तवानिति। श्री भगवान् उवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन् अव्यात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वाम् अधिष्ठाय सम्भवाम्य आत्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वता त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मया माम उपाश्रिता
बहवो ज्ञान तपसा पूता मद्भावम् आगता ये यथा माम प्रपद्यन्ते तांस तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशा कांक्षन्त कर्मणाम सिद्धिं यजन्ते इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशा तस्य कर्तारम् अपि मां विद्य कर्तारम् अव्ययम् न माम कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति माम योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम अकर्मेति काव्योऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्योऽपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गति कर्मण्य अकर्म यः पश्येत् अकर्मणि च कर्मया स बुद्धिमान् मनुष्येषु स युक्तः कर्मकृत् यस्य सर्वे समारंभा काम संकल्प वर्जिता ज्ञानाग्निदग्ध कर्माणं तम आहु पंडितं बुधा त्यक्त्वा कर्म फलासंगं नित्य तृप्तो निराश्रया कर्मण्य अभिप्रवृत्तोऽपि नैव किंचित् करोति सा निराशीर्यत् चित्तात्मा त्यक्त सर्व परिग्रहा शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभिसन्तुष्टा द्वन्द्वातीतो विमत्सरा संसिद्धाव असिद्धौ च कृत्वापि न निबध्यते गतसंगस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञाय आचरत कर्म समग्रं परविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मेण तेन गन्तव्यं ब्रह्म कर्म समाधिना देवम् एवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नाव अपरे यज्ञं यज्ञेनैव उपजीव्यति श्रोत्रादीनि इन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन विषयान् अन्ये इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास तपोयज्ञा योगयज्ञास तथा परे स्वाध्याय ज्ञान यज्ञाश्च यत्य संसित वृता अपाने जुह्वति प्राणं प्राणपानं तथा परे प्राणापान गति रुद्ध्वा प्राणायाम परायण अपरे नियत आहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदा यज्ञक्षपित कल्मषा यज्ञशिष्ट अमृत भुजा यान्ति ब्रह्म सनातनम् नायं लोकोऽस्ति अयज्ञस्य कुतोऽन्य कुरु
पुरुषोत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान विधितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद् यज्ञाच् ज्ञान यज्ञ परन्तप सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनः स तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषाणि दृक्ष्यस्य आत्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तम सर्वं ज्ञानलेवेन वर्जिनं सन्तरिष्यसि यथेधांसि समिद्धोऽग्निर् भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योग संसिद्धा कालेन आत्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति अज्ञश्च अश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परा न सुखं संशयात्मना योग संन्यस्त कर्माणं ज्ञान संच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबद्धन्ति धनञ्जय तस्माद् अज्ञान सम्भूतं हृत्सं ज्ञानसिनात्मना चित्त्वेनं संशयं योगम् आतिष्ठ उत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थो अध्याय। हरे हरे कृष्ण हरे कृष्ण राम राम हरे राम हरे हरे राम राम हरे राम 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 हरे हरे राम। Yeah, Mani Jain Mataji, you can unmute yourself. Hare Krishna. Hare Krishna. You can start. Om Shri Paramatmane Namaha. अथ पंचमोऽध्यायः अर्जुनोवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यत् श्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यास कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाभावो सुखं बन्धात् प्रमुच्यते सांख्ययोगो पृथक् बालः प्रवृत्ति न पंडितः एकम् अप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् सांख्ये प्राप्यते स्थानं तद्योगेरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म
न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्म भूतात्मा कुर्वन् अपि न लिप्यते। नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसलपन् निशन् निमिषन् अपि इन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्ममन्यधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवाम्भसा कायेन मनसा बुद्धया केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् नाकृत्रित्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशतिम् आत्मनः तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धया तदात्मानः तन्निष्ठास्तत्परायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्रह्मणि गविहस्तिनि शुनि चैव स्वपाक्ये च पंडिता समदर्शिनः इह एव तैर्जित सर्गः येषां साम्य स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्ररिष्यते प्रियं प्राप्य नो द्विजेत प्राप्य च प्रियं स्थिर बुद्धिरसम्मूढः ब्रह्मावित् ब्रह्मणि स्थितः बाह्य स्पर्शे श्वसक्त आत्मा विन्दत् आत्मनि यत् सुखं स ब्रह्म योगयुक्तात्मा सुसुखम् अश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय नातेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीर विमोक्षणात् काम क्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्त सुखोऽन्तरारमः तथान्त ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषया क्षीण कल्मषः छिन्द्वेदायतात्मानः सर्वभूताहितेरतः कामचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुषा चैवान्तरे भ्रुवोः प्राणापानो समो कृत्वा नासाभ्यन्तरचारिणो यते इन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसाम सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे
कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम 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 हरे हरे राम हरे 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 राम हरे हरे कृष्ण हरे राम Lakshmi Ishtala Mataji, you can unmute yourself. Yes. Yeah, I'm unmuted, Mataji. Hare You Krishna. can start, Mataji. Hare Krishna. Om Shri Paramatmane Namaha. अथ षष्ठोऽध्यायः श्री भगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्नग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनि योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा इन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्तरेदात्मनात्मानं नामात्मनमवासदयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेत्तात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्ट्रश्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजितकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतच्चित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्याद्योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य युक्त आसीत मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति नात्याश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते सदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्
तद बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्याद् दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योतव्यो योगोर्निर्विणचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसेविन्द्रियाग्रामं विनीयस्य समन्ततः शनैः शनैरुपमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न कश्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्तो नियम्येतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं येन योगिनं सुखममुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जनैव सदात्मानम् योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुनोवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरीव दुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वैश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुनोवाच अयति श्रद्धयोपेतः योगचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिनो भयविभ्रष्टः छिन्नभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपतिः एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः तद्वदन्यः संशयस्यास्य चेतनह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चिद् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते
अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्रं तं बुद्धि संयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धिकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण। हरे कृष्ण हरे कृष्ण हरे राम। Krishnan Prabhu, you can start. हरे कृष्ण। अथ सप्तमोऽध्यायः श्रीभगवान् उवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यतताम् अपि सिद्धानां कश्चिद्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयम् इतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किंचित् अस्ति धनंजय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमताम् अस्मि
तेजस्तेजस्विनाम् अहम् बलं बलवतां चाहं कामरागविवर्जितं धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः राजसास्तामशाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः एभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मां येभ्यः परम् अव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मां येव ये प्रपद्यन्ते मायां एतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञानाः आसुरं भावम् आश्रिताः चतुर्विधा भजन्ते मां जना विक्सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि नानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा माम् एवानुत्तमां गतिं बहूनां जन्मनां अन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वं इति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्त्येऽन्यदेवताः तं तं नियमम् आस्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुम् इच्छति तस्य तस्याचलां श्रद्धां तां येव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनम् ईहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति माम् अपि अव्यक्तं व्यक्तिम् आपन्नं मन्यन्ते माम् अबुद्धयः परं भावम् अजानन्तः मम अव्ययम् अनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको माम् अजम् अव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां त्वे द्वन्द्वमोह निर्मुक्ताः
युक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय माम् आश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे राम राम हरे राम हरे हरे राम हरे कृष्ण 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 हरे हरे रे राम हरे राम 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 हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम Ratna Mataji, you can unmute yourself. Ratna Mataji, Yes, yes, Mataji. you can start now. You can hear me? Yes, we can hear you. You can start, Mataji. Om Shri Paramatmane Namaha. Ata Ashtamodhyayah Akshara Brahma Yogaha. Arjuna Vacha Kim Tad Brahma Kim Adhyatmam Kim Karma Purushottama Adibhutam Cha Kim Proktam Adidaivam Kim Uchyate Adiyajnah Katam Kotra Dehesmin Madhusudana Prayana Kale Cha Katam Neyosi Niyatatmabihi. Shri Bhagavanuvacha Aksharam Brahma Paramam Svabhavodhyatmamam Uchyate Bhuta Bhavodbhava Karaha Visarga Karma Sanjitaha Adibhutam Ksharo Bhavaha Purushaschadi Daivatam Adiyajñoham Evatra Dehe Deha Bhrutamvara Antakale Cha Mameva Smaran Muktva Kalevaram Ya Prayati Samadbhavam Yati Nastyatra Samshayaha Yam Yam Vapi Smaran Bhavam Tyajanyante Kalevaram Tam Tam Evaiti Kaunteya Sada Tadbhava Bhavitaha Tasmat Sarveshu Kaleshu Mamanusmara Yudhya Cha Mayarpita Mano Buddhir Mamyevashyasya Samshayaha Abhyasa Yoga Yuktena Chetasa Nanya Paramam Purusham Divyam Yati Partanu Chintayan Kavim Puranam Anushasitaram Anyoranyam Sam Anusmaredyaha Sarvasya Dataram Achintya Rupam Aditya Varanam Tamasaha Parastat Prayana Kale Manasa Chalena Bhaktya Yukto Yoga Balena Chaiva Bhruvayor Madhya Pranam Aveshya Samayak Satam Param Purusham Upaiti Divyam Yad Aksharam Veda Vido Vadanti Vishanti Yad Yatyo Vitaragaha Yad Ichanto Brahmacharyam Charanti
तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुद्य च मृद्यन्याद्यत्मना प्राणम् आस्थितो योगधारणाम् ओमित्यक्षरं ब्रह्मा व्याहरन् माम् अनुस्मरन् यः प्रयाति त्यजन् देहं स याति प्रमामं गतिम् अन्ये चेत सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् आशश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः ब्रह्मभुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्रिरागमे प्रलीयन्ते तत्रैवाव्यक्तसम्यके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रिरागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तुद्भावो ज्ञाः अव्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो अक्षर इत्युक्ताः तम् आहुः परमां गतिम् यं प्राप्य न निर्वर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्व अनन्यया यस्यान्तःस्थानि भूतानि येन सर्वम् इदं ततम् यात्र काले त्व अनावृत्तिम् आवृत्त्यं चैव योगिनः प्रयातयान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मास उत्तरायणम् तत्र प्रयात गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्ततः कृष्णः षण्मास दक्षिणायनम् तत्र चान्द्रमासं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते ऐक्यायात्यनावृत्तिम् अन्यया वर्तते पुनः नैति श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वम् इदं विदित्वा योगी परं स्थानम् उपैति चाद्यम् ॐ तत्सत्तिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः।
श्री कृष्ण अर्पणमस्तु। हरे कृष्णा कृष्ण कृष्ण हरे राम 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 हरे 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 राम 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 हरे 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 कृष्ण राम हरे राम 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 हरे हरे कृष्ण Rajan Gupta, Prabhu, you can unmute. Yes. Yes. You start, Prabhu. ओम श्री परमात्मे नमः। अथ नवमो अध्याय। श्री भगवान वाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रम् इदम् उत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुम् अव्ययम्। अश्रद्धाना पुरुषाः धर्मस्यास्य परन्तपा अप्राप्य मां निर्वर्तन्ते मृत्यु संसार वर्त्मनि। मया तदम् इदं सर्वं जगत् अव्यक्त मूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषवस्थिताः न च मत्स्थानि भूतानि पश्य मे योगम् ऐश्वरम् भूतभृन्न च भूतस्था ममात्मा भूत भावनाः। यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधार्यये। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुंसतानि कल्पादो विसृजाम्यहम्। प्रकृतिं स्वाम् अव्यष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतिर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय उदासीनवद् आसीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतूनानेन कौन्तेय जगत् विपरिवर्तते। अवजानान्ति मां मूढा मानुषीं तनम् आश्रितम् परं भावम् अजानन्ताः मम भूत महेश्वरम्। मोघाशामोघ कर्मणाः मोघ ज्ञाना विचेतसाः राक्षसीमाम् असुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानुस्ता मां पार्थ देवीं प्रकृतिम् आश्रिताः भजन्ते अनन्यमनसाः ज्ञात्वा भूतादिम् अव्ययम्। सततं कीर्तयन्तो मां पत्नयतस्य दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते। एक्त्यान् पृथक्त्वेन बहुधा विस्तो मुखम् अहं कर्तुर् अहं यज्ञः
स्वधाहम् अहम् औषधम् मंत्रोऽहम् अहम् एवज्यम् अहम् अग्निरहम् हुतम् पिताहम् अस्य जगतः माता धाता पितामहः वेद्यं पवित्रम् ओंकारः ऋक्सां यजुरेव च गतिर्भृता प्रभु साक्षी निवास शरणं सृहति प्रभव प्रलय स्थानं निधानं बीजम् अव्ययम् तपाम्यहम् अहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च असच्चाहम् अर्जुन त्रैविद्यमाम सोमपापूत पापाः यज्ञैर ईष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्य असाध्य सुरेंद्र लोकम असनन्ति दिव्यान् दिविदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमृत्यलोकं विशन्ति एवं ते धर्मम् अनुप्रपन्नाः गतागतं कामा लभन्ते अन्याश्चिन्तयन्तो मां ये जना पर उपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये प्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेवं कौन्तेय यजन्ते विद्धि पूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानान्ति तत्त्वेनातश्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति प्रीतिव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या पृच्छति तद् अहं भक्त उप्यतम् अश्नामि प्रयतात्मनः यत् करोषि यत् अश्नासि यत् जुहोसि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम् शुभाशुभ फलेरेवं मोक्ष से कर्म बंधने ही संन्यास योग युक्तात्मा विमुक्तो माम उपेशसि समोहम सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रिया ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् शूद्राचाराः भजते माम् अन्यभाक् साधुरेव समन्तव्य सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वत शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थ व्यापाश्रित्य येऽपि पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मण पुण्यः भक्ता राजऋषिस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम्
मन्मना भव मद्भक्तः मध्याजिमां नमस्कुरु माम एवेसि युक्त्वेवम् आत्मानं मत्परायणाः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यानां योगशास्त्रे श्री कृष्ण अर्जुन संवादे राजविद्या राजगुह्यं योगो नाम नवमो अध्याय। हरे कृष्ण हरे कृष्णा हरे राम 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 हरे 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 कृष्णा। ओम श्री परमात्मने नमः। अथ दशमो अध्यायः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरगणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजम् अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढ समर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दम शमः सुखं दुःखं भवो भावः भयं च भयम् एव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथक्विधा महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्विताः मच्चित्ता मच्चित्ता मद्गतप्राणाः बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषय सर्वे देवर्षिनारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वम् एतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयम् एवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वं प्राप्य तिष्ठसि कथं विद्याम् अहं योगिं त्वां सदा परिचिन्तयम् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन
भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्री भगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यत कुरु श्रेष्ठ नास्त्यन्त्यो विस्तरस्य मे। अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च। आदित्यानाम् अहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुताम् अस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसुनां पावकश्चास्मि मेरुशिखरिणाम् अहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगुरहं गिराम् अस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसाम् अहं पितॄणाम् अर्यमा चास्मि यमसंयमताम् अहं प्रह्लादश्चास्मि दैत्यानां कालकलयताम् अहं मृगाणां च मगेन्द्रोऽहं वेनतेयश्च पक्षिणां पवताम् अस्मि रामशस्त्रभृताम् अहं झषाणां मकरश्चास्मि स्रोतसाम् अस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च मध्यं चैवाहम् अर्जुन अध्यात्मविद्या विद्यानां वादप्रवदताम् अहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वसामासिकस्य च अहम् एवाक्षय कालः धाताहं विश्वतोमुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिशीर्वाक्च नारीणां स्मृतिर्मेधा धृति क्षमा बृहत्सां तथा साम्नां गायत्री छन्दसाम् अहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं छलयताम् अस्मि तेजस्तेजस्विनाम् अहं जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववताम् अहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं प्यासः कवीनाम् उष्णा कविः दण्डो दमयताम् अस्मि नीतिरस्मि जिगीषिताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवताम् अहं यच्चापि सर्वभूतानां बीजं तत् अहम् अर्जुन न तद् अस्ति विना यत्स्यान् मया भूतं चराचरं नान्तो अस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तः विभूतेर्विस्तरो मया यत् यत् विभूतिमत्सत्त्वं श्रीमद्दुर्जितम् एव वा
तत्तत् एवावगच्छ त्वं मम तेजोश संभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विभूति योगो नाम 10मोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे हरे राम हरे राम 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 हरे राम हरे राम हरे राम हरे हरे राम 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 हरे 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 हरे। Mataji, you can start. राम हरे Mataji, you can start. हरे कृष्ण। धन्यवाद माताजी, दंडवत प्रणाम। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयुक्तं वचस्तेन मोहोऽयं विगतो मम। अवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वत्कमलपत्राक्ष माहात्म्यम् अपि चाव्ययम्। एवम् एतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुम् इच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानम् अव्ययम्। श्रीभगवानुवाच पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगम् ऐश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपम् ऐश्वरम्। अनेकावक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्यभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याभरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यः सहस्रस्य भवेद्युगपद् उत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकधा अपश्य देवदेवस्य शरीरे पाण्डवस्तथा। ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वान् उर्गांश्च दिव्यान् अनेकबाहो नरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं
अन्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वं दुर्निरीक्षं समन्तात् दीप्तानलार्कं द्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययः शाश्वतः धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्यो हृदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा सुरसङ्घा विशन्ति केचित् भीतान् प्राञ्जलयो गुणन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वा स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्यः विश्वेश्विनो मरुतश्चोष्मपाश्चः गन्धर्वयक्षा सुरसिद्धसङ्घाः वीक्षन्ते त्वं विस्मितैश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभस्पृशं दीप्तम् अनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रव्यथितान्तरात्मा कृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वेव काला नलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वा धृतराष्ट्रस्य पुत्रः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथा सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुन्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लीलीयसे ग्रसमानः समन्तात् लोकान् समग्रान् वदने ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवान् उग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुम् इच्छामि भवन्तम् आद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकजयकृत् प्रवृद्धः लोकान् समाहर्तुम् इह प्रवृत्तः वृत्तेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुक्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वम् एव निमित्तमात्रं भव सव्यसाचिन्
द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठः युध्यस्व जेतासि रणे सपत्नान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय इवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्ररुष्यात्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः। तस्माच्च तेन नमिरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सत् असत् तत्परं यत् त्वमादिदेव पुरुषः पुराणं त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वम् अनन्तरूप। वायुर्यमोऽग्नि वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वम् अनन्तवीर्यम् इति विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावः सार्थम् असत्कृतोऽसि विहारशय्या सनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वम् अहं प्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्यद्यधिककुतोऽन्यः लोकत्रयेऽप्य प्रतिमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहमीशम् ईड्यम् पितेव पुत्रस्य सखेव सख्युः प्रिया प्रियायार्हसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शमात्मार्य योगात् तेजोमयं विश्वमनन्तमाद्यम् यन्मे त्वदन्येन ददृष्टपूर्वम् न वेदयज्ञाध्ययनैर्नदानैः न च क्रियाभिः न तपोभिरुग्रैः एवं रूपं शक्यमहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा। मा ते व्यथा मां च विमूढभावः दृष्ट्वा रूपं घोरमिद्रममेदम् व्यपेत विप्रीतमना पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतम् एनं भूत्वा पुनः सौम्यं वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेमं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः
श्रीभगवानुवाच सुदुर्दर्शम् इदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसः न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्ट्वानसि मां यथा भक्त्या त्वनन्यया शक्तः अहम् एवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमाः मद्भक्ता सङ्गवर्जितः निर्वैर सर्वभूतेषु यः स मामेति पाण्डव। ओम तत्सद इति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे हरे राम हरे राम हरे राम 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 हरे हरे राम हरे राम राम हरे हरे। राखी माता जी। हरे कृष्ण माता जी। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। एवं सततयुक्ता ये भक्तया स्वां पर्युपासते ये चाप्य अक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्युक्तेः ते मे युक्ततमा मताः। ये तो अक्षरं निर्देशम् अव्यक्तं पर्युपासते सर्वत्रेकम् अचिन्तयं च कूटस्थम् अचलं ध्रुवम् सन्नियमेन्द्रियग्रामं सर्वत्र समुद्धया ते प्राप्नुवन्ति मय्येव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देवद्विर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्ते उपासते तेषाम् अहं समुद्धर्ता मृत्यु संसारसागर भवानी न चिरात् पार्थ मय्यार्वेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तथा माम् इच्छाप्तुं धनञ्जय। अभ्यासे पये समर्थोऽसि मत्कर्मो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि। अथैतदप्सक्तोऽसि कर्तुं मदोपमाश्रिताः सर्वे कर्मफलं त्यागं तथा कुरु यतात्मवान्। श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्ति अनन्तरम्। अद्वेष्टा सर्वभूतानां नेत्र करुण एव च निर्ममो निरङ्कारः समदुःखसुखशमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः
मय्यर्पितर्मनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनापेक्षः सुचिर्दक्षः उदासीनो गतव्यथाः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोचति न काञ्चति शुभाशुभ परित्यागी भक्तिमान्या स मे प्रिया शत्रु च मित्रे च तथा मानापमानयोः शीतोष्ण दुःखे सुख दुःखेषु समासाङ्गविवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेता स्थिरमतिः भक्तिमान्य मे प्रियो नरः ये तु धर्मामृतम् इदम् यथोक्तं पर्युपासते श्रद्धाना मत्परमः भक्तास्तेतीव मे प्रिया ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे हरे राम राम हरे हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम Setu Mataji, Setu Lakshmi Mataji, you can unmute yourself. Yes, Mataji. Hare Krishna. You can start your video, Mataji. Om Shri Paramatmane Namaha. Adatra Sodaso Adhyatayaha. Arjuna Uvacha. Prakritim Purusham Chaiva Kshetram Kshetranyam Yevacha Yedat Vedidum Jichami Jnanam Nyeyam Cha Keshava Sri Bhagavan Uvacha Idam Shariram Kaundeya Kshetram Jityabhidiyate Yedatyo veti tam parahu Kshetrakya yidi tatvidaha Kshetrakyam chabimam viddhi Sharva kshetreshu parada Kshetrakyo jnanam Yadatyak jnanam madam mama Kshetram yaccha yatrukcha yad vihari yadascha yadatta sachatyo yad prabhavascha tat samasena me shrunu shrubir pahuda gitam sandopir vividai prataha brahma shutra pataischaiva हे मद्भिर्विनय सिदहि महाभूतान् यहंकारः बुद्धिरव्यक्तं येव च इन्द्रियाणि षदैकं च पञ्चचेन्द्रियगोचरः इच्छा द्वेष सुखं दुःखं संघातश्चेदना त्रुटि एतत् क्षेत्रं समासेन सविकारम् उदाहृतं कृतम्
अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियादेषु वैराग्यम् अनङ्कार एव च जन्मयुक्त जरा व्याधि दुःख दोषानुदर्शनम् असक्तिरनभिष्वङ्कः पुत्रतारगृहादिषु नित्यं समचित्तत्वम् इष्टानिटोपपत्तिषु मयि सानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवितम् अरधिर्जन संसति आध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत्यतो अन्यथा ज्ञेयं यत् प्रवक्ष्यामि यज्ञात्वमृतम् अनुष्णुते अनादिमत्परं ब्रह्म न सत्तन्नासत् उच्यते सर्वतः पाणिपादं तद सर्वोदिशि शिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणापासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् असरं चरणं एव च सुष्मत्वात् अविज्ञेयं दूरस्थं चान्दिके च दत अविभक्तं च भूतेषु विभक्तं इव च स्थितितम् ऊदभद्रुजदज्ञेयं कृष्णु प्रभव विष्णु च ज्योतिषाम् अविदज्योति तमस परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समतः सतः मद्भक्त एतद् विज्ञाय मद्भावो बध्यते प्रकृतिं पुरुषं चैव विद्यनादि भूपावपि विकारं च गुणां चैव वित्ति प्रकृति संभवान् कार्यकारण कर्तृत्वे केतु प्रकृति उजयते पुरुष सुख दुःखानां भोक्तृत्वे केतुरुदयते पुरुष प्रकृति हि पुंक्ते प्रकृति जान गुणा कारणं गुणो संकस्य सदत्सत्यो निषन्मसु उभद्रष्टानुमन्दा च भर्तभोक्ता महेश्वरः परमात्मेति चाप्युक्तः देकेऽस्मिन् पुरुष परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्धमानोऽपि न स भूयो अभिजायते दयानेन आत्मानि पश्यन्ति केचित् आत्मानम् आत्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अनन्यत्व एवम् अजानन्तः श्रुत्वान्येप्य उपासते अब्देऽपि चादितरन्तेव
मृत्युं कृतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरं संगमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्विति परतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्सु अविनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितं ईश्वरं न हि कीनति आत्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः पश्यति ततात्मानम् अकर्तारं च पश्यति यदा भूतपृथक्भावम् एकस्थम् अनुपश्यति तदयेव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वा निर्गुणवात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय नरकरोति न लिप्यते यदा सर्वगतं संयात्य आकाशं नोपलिप्यते सर्वत्र वस्थितो देहे तदात्मानोपलिप्यते यदा प्रकाश्यत्येकः कृष्णं लोकम् इमं रवि क्षेत्रं क्षेत्रि तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञोर्येवम् अन्ध्रं ज्ञानशुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्तत्इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्र ज्ञान विभाग योगा नाम त्रयोदशोऽध्यायः हरे कृष्ण हरे कृष्ण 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 हरे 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 राम कृष्ण हरे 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 राम कृष्ण कृष्ण हरे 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 राम हरे राम कृष्ण Hare Krishna Bhushan, you can start now. हरे कृष्ण अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात्
प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य नेत्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमस्सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं दत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसौ भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतां त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुख Mataji, we can't hear her, no? Yeah, Mataji. Yes, Mataji. I think some power cut problem. Mataji, you want to continue? Netra Mataji. Yeah, Hare Krishna, Mataji.
You can conclude that. समदुःख सुख स्वास्थः समालोष्टा समाकाञ्चनः तुल्या प्रिया प्रियो धीरस् तुल्या निन्दात्मसंस्तुतिः मनापामा मनोस्तुल्या तुल्यो मित्रैर्प पाकशायुः सर्वारंभं प्रतित्यागी गुणैतीता स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सा गुणान् समतीतैतान् ब्रह्म भूयाय कल्पते ब्राह्मणो हि प्रतिष्ठाहं वृत्त्यस्य व्यवसाय च शाश्वतस्य च धर्मस्य सुखस्य च कनिष्कस्य च। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रयो विभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे कृष्ण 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 हरे हरे राम राम Hare Krishna, Vandana Mataji. Unmute yourself. Let's start. अथ पंचदशोऽध्यायः श्री भगवान् उवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तशाखा गुणप्रवृद्धा विषये प्रवाला अधश्च मूलानि संततानि कर्मानुबन्धानि मनुष्यलोके निरूपमस्य तत्त्वोपलभ्यते नान्तो न चादि न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत् प्रवृत्ति प्रसृता पुराणी निर्माणमोहा चित्तसङ्गदोषा अध्यात्मं नित्या विनिवृत्तकामाः द्वन्द्वेन मुक्ताः सुखदुःखसङ्गैर् गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भास्यते सूर्यो न शशाङ्को न पावकः यद् गत्वा न निवर्तन्ते तत्ताम परमं मम ममेवांशो जीवलोके जीवभूत सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत्वाप्नोति यच्चाप्युत कर्मतीश्वर गृहीतवित्तानि संयाति वायुर्गन्धानि वाशयात् श्रोतं चक्षुस्पृशं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि उच्चानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्युत्कृतात्मानो नैनं पश्यन्त्य चेतसः यदादित्यगतं तेजो जगत्भास्यतेऽखिलं यच्चन्द्रमसि यच्चाङ्गनो तत्तेजो विधिमामकम् गमाविश्य च भूतानि धारयाम्यहं ओजसा उष्णामि चौषधि सर्वा
सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तं पञ्चाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदये सन्निविष्टो मत्तः स्मृतिर्ज्ञानम् ओहनं च वेदेश सर्वैरमेव वेदो वेदान्तकृद्वेदविदेव चाहम् द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तम पुरुषस्तमन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विभर्तव्य य ईश्वरः यस्मात् शर्मतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मिं लोके वेदे च विथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् पश्यति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदं मुक्तं मया नघ एतत् बुद्धिवा बुद्धिमानः स्यात् कृतकृत्यस्य भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे हरे राम हरे राम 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 हरे हरे राम हरे हरे राम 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 हरे माताजी स्टार्ट माताजी। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पो विमानश्च क्रोधपार्युष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतौ सर्गलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगत् आहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतं दृष्टिम् अवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः जयाय जगतो हिताः कामानाश्रित्य दुष्पूरं डम्बमाना मदन्विताः मोहा गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तम् अपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतवत् इति निश्चिताः आशपाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्येनार्थसञ्चयान् इदम् अद्यमयं लब्धा इमं प्राप्स्ये मनोरथम् इदम् अस्तीदमपि मे भविष्यति पुनर्धनम्
असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरो अहं भोगी सिद्धोऽहं बलवान् सुखी आद्यो बीजनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षसे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्त मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसंभाविता स्तब्धा धनमानमदान्विता यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं संश्रिताः माम् आत्मपरदेहेषु प्रदविष्यन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रम् अशुभान् आसुरीष्वेव योनिषु आसुरीं योनि आपन्ना मूढ जन्मनि जन्मनि माम् आप्रैप्यैव कौन्तेय ततो यान्यदमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः काम क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नरः अचरत्यात्मनः श्रेयः ततो याति परां गतिं यशास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिम् अवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शस्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दैवासुर संपद विभाग योगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम। Hare Krishna Sneha Mataji. Unmute yourself and start from the beginning. ओम श्री परमात्मने नमः। सप्तदशोऽध्यायः। श्रद्धाय विभाग योग नाम। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवानुवाच त्रिविधा भवति श्रद्धा देहिनौ सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मायचैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमौ शृणु। आयुः सत्त्वबलारोग्य
सुखप्रीतिविवर्धनः रस्या स्निग्धा स्थिरा रुद्या आहारा सात्विकप्रियः कट्वम्लवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजस्येष्टा दुःखशोकामयप्रदः यातयामै गतरसं पुटिपर्यूषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदिष्टो य इज्जते यष्टव्यमेवेति मन्नस् समाधाय स सात्विकः अभिसन्धाय तु फलं दर्भार्थमपि चैव यत् इज्जते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमसुष्टान्नं मन्त्रिहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्राज्ञं पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येत तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरहि अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियेते तदिह प्रोक्तं राजसञ्चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदारुतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानमपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदारुतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोम इत्युदारुत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तद्दित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपाठयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया युतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योग नाम
सप्तदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीरसतु शुभं भवतु। हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे राम राम हरे राम हरे राम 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 हरे हरे। हरे कृष्णा टू एवरीवन। ओम श्री परमात्मने नमः। अथ नामष्टोऽध्यायः। अर्जुन उवाच सन्न्यास्यास्य महाबाहो तत्त्वम् इच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां नास्त्यं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्यागं दोषवद्धित्येके कर्म प्राहुर्मनीषिणः। यज्ञादानतपः कर्म न त्याज्यम् इति चापरे निश्चयामि तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुष व्याघ्रः त्रिविधा सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञदानं तपश्चैव पावनानि मनीषिणाम्। एतानि अपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्युत्तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामस परिकीर्तितः। दुःखम् इत्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यम् इत्येव यत्कर्म नियतं क्रियते अर्जुन संगम त्यक्त्वा फलं चैव त्याग सात्विको मतः। न देष्टा कुशलं कर्म कुशलेनानुसज्जते। त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते। अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवत्यागीनां प्रेत्य न तु सन्न्यासिनं क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवीं चैवात्र पंचमम्। शरीरवान् मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पाञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते अत्वापि स इमा लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म करतेति त्रिविधा कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः रोचते गुणसाङ्ख्याने यथावत् शृणुतान्यपि। सर्वभूतेषु येनैकं भावम् अव्ययं निक्षते भक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वे तज्ज्ञानं विधि राजसं। यत्तु कृष्णावदेः कस्मिन् कार्ये शक्तम् अहैतुकम् अतत्वार्थवदल्पं च तत्तामसम् उदारतं नियतं संगरहितम् अरागदेव सतः कृतम् अफलप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कामे
वस्तुना कर्म साहंकारेण वा पुनः क्रियत बहुलायासं तद्राजसमुदारतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्यत्तामसमुच्यते मुक्तसङ्गो नहादि दत्युत्साह समन्विताः सिद्ध्या सिद्धयोर्निर्विकारः कर्ता सात्विक उच्यते रागे प्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्विता कर्ता राजस परिकीर्तितः अयुक्त प्राकृतः स्तब्धः साथो नस्कृतिकोलसः विषादे दीर्घसूत्री च कर्ता उच्यते बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधां शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय पृथिवीं च निवृत्तिं च कार्यकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्मान् अधर्मां च कार्यं चाकर्यम् एव च अयथावत प्रजानाति बुद्धि सा पार्थ राजसी अधर्मम् इत्या मन्यते तामसावृता सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मना प्राणेन्द्रियक्रियाः योगेनाव्याभिचारिण्या धृति सा पार्थ सात्विकी यया तु धर्म कर्म कामार्थान् धृत्यान् धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं न गच्छति दुःखान्तं च निगच्छति यत्तदग्रे विषम् इव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यद्यदग्रे मृतोपमं परिणामे विषम् इव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनम् आत्मनः निद्रालस्य प्रमोदत्थं तामसम् उदारतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण्य क्षत्रिय विषं शूद्राणं च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोदमस्तप शौचं शान्तिमार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दक्षं यूढे चाप्य पलायनं दानम् ईश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषि गोरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रास्यापि स्वभावजं स्वे स्वे कर्माण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतसिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स कर्मणा तम् अभ्यार्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म पूर्वं नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वरम्भा हि दोषेण धूमेनाग्निरिवावृताः अशक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहाः निष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा
रागद्वेषौ व्युदस्य च विविक्त सेवी लघ्वासी यत वाक्काय मानसः ज्ञानयोगपरो नित्यं वैराग्यं समुपश्रिताः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः सन्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरम् सर्वकर्मण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात् अवाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारान् न श्रोष्यसि विनङ्क्षसि यद् अहङ्कारम् आश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायास्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यावसोऽपि तत् ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया त्वमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इत्ते ज्ञानम् अख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतद् अशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढम् इति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्यजी मां नमस्कुरु माम् एवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते नातपस्काय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां यो भ्यस्युयति य इदं परमं गुह्यं मद्भक्तेष्वाभिधास्यति भक्तिं मयि परां कृत्वा माम् एवैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अध्यस्य ते च इमं धर्म्यां संवादमाव्योः ज्ञानयज्ञेन तेनाहम् इष्टस्याम् इति मे मतिः श्रद्धावान् अनसूयाश्च शृणुयाद् अपि नोर्नरः सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोह प्रणस्तस्ते धनञ्जय अर्जुन उवाच नाष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इतिहं वसुदेवस्य पार्थस्य च महात्मनः संवादम् आश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजं संश्रित्य संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं दृश्यामि च मुयुर्मुहुः तच्च संश्रुत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् दृश्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानितिर्मतिर्मम ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम
अष्टादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे हरे राम राम, हरे राम राम हरे राम हरे, हरे हरे कृष्णा कृष्णा हरे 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 राम हरे कृष्णा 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 हरे हरे राम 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 हरे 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 कृष्णा हरे कृष्ण हरे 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 राम हरे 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 राम Hare हरे Krishna, राम everybody. राम Hare हरे Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram हरे Ram. हरे Everybody, thank you. Thank you. So nice. Everybody is chanting, and very, very auspicious to chant Bhagavad Gita on the day of Ekadashi, and with the love, devotion, faith. It's very happy. My desire is that every day you should very carefully read Bhagavad Gita, and the words of Bhagavad Gita has come from Krishna's mouth, and also reading the purports, try to understand. Srila Prabhupada, great heart, a heart of, just like, see, example is like when Hanumanji says Jai Shri Ram, and when we say, there's a lot of difference. Okay? So when Krishna, we are just like Draupadi calls, there is a lot of love and faith. So even though you are all wonderful devotees, but we have to grow in our love and faith. And that will help by chanting Gita, and also by reading, by chanting Hare Krishna, and also reading. Sometimes we do not understand why we read. I understood. No, read. Every moment you read, every line you read, your faith increases. Faith increases. And then when faith is developed, you can see Krishna face to face. Only thing is our faith. So great Acharya like Prabhupada, we associate with them. Even though once Prabhupada came to some place and he said, please believe me when I tell you, you are not the body, you are soul. Small thing. But the faith and conviction shakes everybody. That is a great Acharya's contribution. So please read all the whole book Bhagavad Gita as it is, line by line, carefully. We are there to help you. If there is any way you feel that we can help you understand Bhagavad Gita, that will be fantastic. And I think some of you have not seen, your beautiful temple is about to come up. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Okay, thank you. I think the rest you all know. So it's a great opportunity for us. If you go to Mayapur, Vrindavan, some of you came with us. How beautiful is the place. And we see to that place, we don't even feel like coming back, isn't it? So that is our desire, to not only to develop a temple, to develop beautiful atmosphere where so many devotees, the love, affection, stay together, and they like to serve the Lord. So my request is you all can participate. The temple construction is in full swing now, and we need help to finish it. Everybody says, when are you going to finish? So we want to finish in 1 year. So it's a 20 crore rupee project. So it needs, and my desire is Madhukari. Madhukari, you know what? Little, so it doesn't affect anybody, and I'm happy.
And at the same time, I feel I'm part of the beautiful temple coming up. So in this, when the facility comes up, it's very beautiful because a lot of people will get an opportunity. That is our desire. So I put the sevas, anybody, small seva also, Ekadashi is auspicious, we can participate. And otherwise, you can always write to me if anything is there about this. Okay, visit Mangalore also whenever you plan, and continue studying Bhagavad Gita. See this, my email is there. Yeah, this clear. Netra has written. Anything is there, you can write to me. Okay, thank you so much for participating in this Gita chanting yagna, and is giving opportunity to so many people to hear Bhagavad Gita. Even after the class is over, many people sit. And this was the first program we started. And today we have also for children's and one more batch for youth. So 3 batches are running parallelly. Any time which is convenient to you, you can participate. Thank you very much, everybody. Hare Krishna. Hare Krishna, Hare Krishna. Hare Krishna. Hare Krishna. Thank you so much. Hare Krishna, Prabhuji. Thank you so much, Prabhuji. Hare Krishna. Hare Krishna. Hare Krishna, Prabhuji. Hare Krishna, Prabhuji. Ekadashi, chant more. Everybody chant more. Hare Krishna. Hare Krishna, Prabhuji.